तत्त्वबोध् पार्ट् टु कण्टिन्यूड् रसिटेशन् पारायणम् अथ चतुर्विंशतितत्त्वोत्पत्तिप्रकारं वक्ष्यामः ब्रह्माश्रया सत्त्वरजस्तमो गुणात्मिका माया अस्ति ततः आकाशसम्भूतः आकाशाद्वायुः वास्तेज तेजस आपह अभ्यपृथिवीतेषा पंचतवा मध्य आकाश से सात्कांशा श्रोत्रेन्द्रियूत वास्त्त्त्त्त्त्त्त्त्त्कांशाविंद्रिम संभूत अग्नेस्सात्त्विकांशाच्चक्षुरिन्द्रियं सम्भूतम् जलस्य सात्विकांशात् रसने पृथिव्याः एतेषां पञ्चतत्त्वानां समष्टि सात्विकांशात् मनोबुद्ध्यहङ्कारचित्त तान्तह करणानी संभूतानी संकल्प विकल्पात्मकम मनः निश्चयआत्मिका बुद्धिः अहंकारता अहंकारः चिंतनकर्त्री चित्तम् मनसो देवता चन्द्रमाः बुद्धेः ब्रह्मा अहङ्कारस्य रुद्रः चित्तस्य वासुदेवः एतेषां पञ्चतत्त्वानां मध्ये आकाशस्य राजसांशाद् वागिन्द्रियसम्भूतम् वायो राजसांशात् पाणिन्द्रियं सम्भूतम् जलस्य राजसांशात् उपस्थेन्द्रियं सम्भूतं पृथिव्या राजसांशात् गुदेन्द्रियं सम्भूतम् एतेषां समष्टिराजसांशात् पञ्चप्राणाः सम्भूताः एतेषां पञ्चतत्त्वानां तामसांशात् पञ्चीकृत् पञ्चतत्त्वानि भवन्ति पञ्चीकरणं कथम् इति चेत् एतेषां पञ्चमहाभूतानां तामसांशस्वरूपम् एकमेकं एकम भूतं द्विधा विभज्य एकमेकमर्थं पृथक् तूष्णीं व्यवस्थाप्य अपरमपरमर्थं चतुर्थां विभज्य स्वाधर्मन्येषु अर्थेषु स्वभागचतुष्टयसंयोजनं कार्यम् तदा पञ्चीकरणं भवति एतेभ्यः पञ्चीकृत्पञ्चमहाभूतेभ्यः स्थूलशरीरं भवति एवं पिण्डब्रह्माण्डयोरैक्यं सम्भूतम् स्थूलशरीराभिमानि स्थूलशरीराभिमानीजीवनामकं ब्रह्मप्रतिबिम्बं भवति स एव जीवः प्रकृत्या स्वस्मात् ईश्वरं भिन्नत्वेन जानाति अविद्योपाधिः सन् आत्मा जीव इत्युच्यते मायोपाधि सन् आत्मा ईश्वर इत्युच्यते एवम् उपाधिभेदात् जीवेश्वरभेददृष्टिः यावत्पर्यन्तं तिष्ठति तावत्पर्यन्तं जन्ममरणादिरूपसंसारो न वर्तते तस्मात् कारणान्न जीवेश्वरयोर्भेदबुद्धिस्वीकार्या ननुसाहङ्कारस्य किञ्चिज्ञस्य जीवस्य निरहङ्कारस्य सर्वज्ञस्य ईश्वरस्य तत्त्वमसीति महावाक्यात् कथं भेदबुद्धिः स्यादुभयोः विरुद्धधर्माक्रान्तत्वात् इति चेत् न स्थूलसूक्ष्मशरीराभिमानी त्वं पदवाच्यार्थः उपाधिविनिर्मुक्तं समाधि शुद्धं चैतन्यं त्वं पदलक्ष्यार्थः एवं सर्वज्ञत्वादिविशिष्ट ईश्वरः तत्पदवाच्यार्थः उपाधिशून्यं श्रुतचैतन्यं तत्पदलक्ष्यार्थः एवं च जीवेश्वरयो चैतन्यरूपेणाभेदे बाधकाभावः एवं च वेदान्तवाक्यै सद्गुरु उपदेशेन च सर्वेष्वपि भूतेषु येषां ब्रह्मबुद्धिरुत्पन्ना ते जीवनमुक्ताः इत्यर्थः ननु जीवनमुक्तः कः यथा देहोऽहं पुरुषोऽहं ब्राह्मणोऽहं शूद्रोऽहमस्मीति दृढनिश्चयस्तथा नाहं ब्राह्मणः न ना शूद्रः न पुरुषः किन्तु असङ्गः सच्चिदानन्दस्वरूपः प्रकाशरूपः सर्वान्तरयामि चिदाकाशरूपोऽस्मीति दृढनिश्चयरूपोपरोक्षज्ञानवाञ्जीवन्मुक्तः ब्रह्मैवाहमस्मीत्यपरोक्षज्ञानेन निखिलकर्मबन्धविनिर्मुक्तः स्यात् कर्माणि कतिविधानि सन्तीति चेत् आगामि सञ्चितप्रारब्धभेदेन त्रिविधानि सन्ति ज्ञानोत्पत्त्यनन्तरं देहकृतं पुण्यपापरूपं कर्म यदस्ति तदागामीत्यभिधीयते सञ्चित् किम् अनन्तकोटिजन्मनां बीजभूतं सत् यत्कर्मजातं पूर्वार्जितं तिष्ठति तत्सञ्चिज्ेयम् प्रारब्धकर्म किमिति चेत् इदं शरीरमुत्पाद्य इहलोके लोके एवं सुखदुःखादिप्रदं यत्कर्म तत्प्रारब्धं भोगेन नष्टं भवति प्रारब्धकर्मणां भोगादेव क्षय इति सञ्चित् कर्मब्रह्मैवाहम् इति निश्चयात्मकज्ञानेन नश्यति आगामीकर्मापि ज्ञानेन नश्यति किञ्च आगामीकर्मणां नलिनीदलगतजलवत् ज्ञानिनां सम्बन्धो नास्ति किञ्च ये ज्ञानिनं स्तुवन्ति भजन्ति अर्चयन्ति तान् प्रति ज्ञानीकृतम् आगामि पुण्यं गच्छति ये ज्ञानिनं निन्दन्ति दुषन्ति दुःखप्रदानं कुर्वन्ति तान् प्रति ज्ञानीकृतं सर्वमागामि क्रियमाणं यद् वाच्यं कर्म पापात्मकं तद् गच्छति सुहृदः पुण्यपापकृतं दुहृदः पुण्यपापकृत्यं गृह्णन्ति तथा चात्मवित्संसारं तीर्त्वा ब्रह्मानन्दम् इहैव प्राप्नोति तरति शोकमात्मवित् इति श्रुतेः तनु त्यज वश्यापचेथ ज्ञान संाप्तिसम मुक्ता पादाचार्य प्रणीतः तत्वबोध पादाचार्यप्रणीत समाप्तम् प्रकार तत्स